Hello everyone. Today we will do the page number 17 of the book Sugam Sanskritam Bhag 1. So let's start. एतत् कार्यान्नम् अस्ति. एतत् चलति. एतानि चक्राणि सन्ति. एतानि अपि चलन्ति. एतत् आम्रम् अस्ति. एतत् मधुरम् अस्ति. एतानि आम्राणि सन्ति. एतानि अपि मधुराणि सन्ति. एषः नरः हस्ति. एते नराः हसन्ति. एषः घटः अस्ति. एते घटाः सन्ति. एषा छात्रा पठति. एताः छात्राः पठन्ति. एषा अजाः चरति. एताः अजाः चरन्ति. एतत् पत्रम् अस्ति. एतानि पत्राणि सन्ति. एतत् पुष्पं विकसति. एतानि पुष्पाणि विकसन्ति. अधीतम्. Now we know. एषः बालः गच्छति. एषा कन्या गच्छति. एतत् यानं गच्छति. एते बालाः गच्छन्ति. एताः कन्याः गच्छन्ति. एतानि यानानि गच्छन्ति. Thank you.